हरि ओं नमो नमः सर्वेभ्यः नमो नमः। अद्य श्रावणमासस्य शुक्लपक्षस्य पञ्चदशदिवस अर्थात् अयं तिथि पूर्णिमातिथि वर्तते। अयं पूर्णिमातिथि अस्माकं कृते तु महत्त्वपूर्णतिथि वर्तते। कारणम् अद्य रक्षाबन्धनपर्व तथा संस्कृतदिवसः वर्तते। अयं दिवसः अस्माभिः रक्षाबन्धनपर्व तथा संस्कृतदिवसरूपेण परिपाल्यते। तदर्थम् अयं दिवसः अयं तिथि अस्माकं कृते महत्त्वपूर्णः वर्तते। तदर्थम् अहं संस्कृतस्य महत्त्वविषये किञ्चित् वक्तुम् इच्छामि। तस्मात् प्राक् शिववन्दना। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। सर्वादौ वयं जानीमः संस्कृतशब्दस्य कः अर्थः। संस्कृतशब्दस्य अर्थः भवति संस्कारितभाषा, परिमार्जितभाषा, संशोधितभाषा तथा संयुक्तभाषा। संस्कृतभाषा पृथिव्यां विद्यमानासु भाषासु एकमात्र भाषा। या भाषा तो संस्कारितभाषा अर्थात संस्कारस्य शिखरे एव विराजमाना भाषा। अन्याः सर्वा भाषा तो संस्कारं प्रति गच्छन्ति, किन्तु संस्कृतभाषा पृथिव्याम् एका एव भाषा, या भाषा संस्कारितभाषा। वयं जानीमः संस्कृतभाषा सर्वप्राचीनभाषा। पृथिव्यां विद्यमानासु भाषासु प्राचीनतमा भाषा संस्कृतभाषा तथा न केवलं प्राचीनभाषा अपि तु संस्कृतभाषा तु वैज्ञानिकभाषा वर्तते। कथं वैज्ञानिकभाषा? कारणं संस्कृतभाषायां ये वर्णाः सन्ति ते तु व्यवस्थितवर्णाः, तेषाम् उच्चारणस्थानं भिन्नं भिन्नं वर्तते। तदर्थम् एषा भाषा वैज्ञानिकभाषा। कथं? यथा संस्कृतवर्णमालायां सत्रयमस्ति, स श ष। सत्रयाणाम् उच्चारणस्थानं तु भिन्नं भिन्नं वर्तते। यथा स अस्य उच्चारणस्थानं दन्त, श अस्य उच्चारणस्थानं तालु, ष अस्य उच्चारणस्थानं मूर्धा। यदि वयम् एतेषाम् उच्चारणं व्यवस्थितक्रमेण सम्यक् रूपेण करिष्यामः तर्हि अस्माकं जिह्वायाः व्यायामः सम्यक्तया भवति। अनेन किं भवति? अनेन अस्माकं मस्तिष्कः सक्रियः भवति। कारणम् अस्माकं जिह्वया सहित अस्माकं मस्तिष्कस्य प्रत्यक्षसम्पर्कः अस्ति। जिह्वया सम्यक् सञ्चालनेन अस्माकं मस्तिष्कः सक्रियः भवति, अस्माकं स्मरणशक्तिः वर्धते। तदर्थं जिह्वाया व्यायामनिमित्तं संस्कृतस्य उच्चारणं बाल्यकालादेव करणीयं। प्राचीनकाले गुरुकुलव्यवस्थायां सर्वे शिष्याः तु बाल्यकालादेव संस्कृतस्य उच्चारणं कृतवन्तः। तदर्थं तेषां स्मरणशक्तिः अधिका आसीत्। ते तु 10,000, 15,000, 20,000 मन्त्राः तु कण्ठस्थीकृतवन्तः। तदर्थं तेषां स्मरणशक्ति मत् अपेक्षा अधिका आसीत्। कारणं तस्मिन्नेव समये वेद तु श्रुत्वा एव स्मृतवन्तः। तदर्थं वेदस्य वर्तमान अपरः नाम श्रुति वर्तते। कारणं श्रुत्वा एव वेदस्य कण्ठस्थीकरणं ते कृतवन्तः। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। भारतं समग्रविश्वं जानाति केवलं भारतस्य संस्कृति तथा भारतीय संस्कृतभाषा। संस्कृत भाषा तथा भारतीय संस्कृति
एतया कृते समग्रविश्वं भारतं जानाति। तदर्थं तु अस्माकं कर्तव्यं संस्कृतभाषायाः सम्यक् रक्षणं, सम्यक् कथनं, सम्यक् तया पालनं। संस्कृतभाषायां सर्वबृहत् शब्दभाण्डारः वर्तते। तत्र तु बहवः शब्दाः सन्ति, येषां शब्दानाम् एकस्मिन् अभिधाने तु लिपिबद्धाः न भवन्ति। तदर्थं संस्कृतस्य परिपूर्ण अभिधानग्रन्थः न वर्तते। नासा इत्यस्य संस्था अनुसारं संस्कृतभाषा पृथिव्यां व्यर्थहीना एकमात्र भाषा वर्तते। अर्थात यस्य द्वि अर्थ नास्ति। अर्थात संस्कृत भाषा द्व्यर्थहीना भाषा, जिसका दो अर्थ नहीं है, एक ही अर्थ है। पृथिव्यां जा संस्कृति वर्तते, भारतीय संस्कृति, सा संस्कृति तो श्रेष्ठ, सर्वश्रेष्ठ वर्तते। तदर्थम इयं संस्कृति तो अस्माभिः रक्षणीया। इयं संस्कृति यदि अस्माभिः रक्षणीया तर्हि सर्वाद अस्माकं भाषा रक्षणीया वर्तते। यदि भारतीय संस्कृति तो संस्कृत भाषा आधारिता। संस्कृत भाषा यदि सुरक्षिता अस्ति तर्हि भारतीय संस्कृति अपि सुरक्षिता भविष्यति। यदि भारतीय संस्कृत भाषा सुरक्षिता नास्ति तर्हि भारतीय संस्कृति अपि सुरक्षिता न भविष्यति। तदर्थं संस्कृतस्य अवहेलनम् अस्माभिः न करणीयम्। संस्कृत भाषा संगणकस्य सहायक भाषारूपेण परिगण्यते। षष्ठ प्रजन्मनः संगणक यंत्रम अर्थात 6th जनरेशन कंप्यूटर तथा सप्तम प्रजन्मनः संगणक यंत्रम तु संस्कृत भाषा आधारितं निर्मीयमानम् अस्ति। अर्थात 6th जनरेशन कंप्यूटर संस्कृत भाषा आधारितम् अस्ति, निर्मीयमानम् अस्ति। तत्तु अस्माकं 25-अधिक-द्विसहस्र वर्षे आगच्छन्ति इति आशां कुर्मः। फोर्ब्स मैगजीन् अनुसारं संस्कृत भाषा तो संगणकस्य कोमलतंत्र सहायक भाषा। अर्थात फोर्ब्स मैगजीन अनुसारं संस्कृत भाषा कंप्यूटर सहायक भाषा, कंप्यूटर सॉफ्टवेयर उपयोगी भाषा वर्तते। जर्मनी देश अनुसारं संस्कृत भाषा तथा संस्कृतस्य यः साहित्य भाण्डार अस्ति तत्तु रत्नसागर इव। संस्कृत भाषा तथा संस्कृत साहित्यस्य साहित्य भाण्डार रत्नसागर इव वर्तते। यत्र मंथनेन मानवजातेः मूलं ज्ञान विज्ञान प्रयुक्ति भविष्यत् संभावना अस्माभिः ज्ञायते। यदि अस्माकम् अवहेलनेन भारते संस्कृत भाषा विलुप्ता भवति तर्हि जर्मनी देश एव भविष्यति संस्कृतस्य धारक वाहकश्च। यदि वयम् अवहेलनं करिष्यामि संस्कृतभाषां तर्हि संस्कृतभाषा भारते विलुप्ता भविष्यति। तदा जर्मनी देश एव भविष्यति एकमात्र संस्कृतस्य धारकः वाहकश्च। कारणं जर्मनी देशे 12 विश्वविद्यालयेषु तथा 200 विद्यालयेषु संस्कृतभाषा पाठ्यते। तदर्थम् अस्माभिः अपि जागरिताः भवितव्या। संस्कृतं विना भारतं वक्तुं न शक्नुमः। कारणं संस्कृतेन सुसम्पन्नं भारतम् उच्यते। संस्कृतेन विना देश केवलं चण्ड्यच्यते। यदि वयं
संस्कृतस्य अवहेलनं कुर्मः तदा किं भविष्यति, अस्माकं संस्कृतिः भारतात् विलुप्ता भविष्यति, तदा भारतीया संस्कृतिः अपि विलुप्ता भविष्यति। तस्मिन्नेव समये वयं भारतं वक्तुं न शक्नुमः, तदा केवलं भारतम् इण्डिया एव वक्तुं शक्नुमः। कारणं भारतशब्दस्य अर्थः भवति भा अर्थात् आध्यात्मिकज्ञानं, भा इति अर्थः भवति आध्यात्मिकज्ञान, रत अर्थात कंटिन्यूअस, जो रथ है। यह भारत शब्द का अर्थ होता है भा अर्थात आध्यात्मिक ज्ञान, रथ अर्थात जो आध्यात्मिक ज्ञान में जो देश रथ है वही है भारत। तथा यदि वयम आध्यात्मिक ज्ञाने रताः न भविष्यामः तर्हि तदा भारतं वक्तुं न शक्नुमः, केवलम् इण्डिया एव वक्तुं शक्नुमः। तदर्थम् अस्माभिः भारतस्य संस्कृतं तु अस्माभिः रक्षणीयः। सर्वान्ते सर्वेभ्यः रक्षाबन्धनपर्वणः तथा संस्कृतदिवसस्य वर्धापनानि शुभकामनाश्च। धन्यवादः। नमो नमः।